दशमस्कन्धः अथ सप्तपञ्चाशत्तमोऽध्यायः 57th chapter। श्रीशुक उवाच विज्ञातार्थोऽपि गोविन्दः दग्धान् आकर्ण्य पाण्डवान् कुल्यकर्णे सह रामो ययौ कुरून् कृपं स विदुरं गान्धारीन्द्रोणमेव च कौच संगम्य हा कष्टं हिति हा ऊचतुः तद् अन्तरं राजन् शतधन्वानमूचतुः क्रूरः कृतवर्माणो मणिः कस्मात् न गृह्यते योद्धव्यं सम्प्रतिश्रुत्य कन्यारत्नं विगर्ह्यनः कृष्णाय अदात् न सत्राजित् कस्माद्रातरम् अन्वियात् एवं भिन्नं मतिस्ताभ्यां सत्राजितम् असत्तमः नामवधि लोभात् स पापः क्षीणजीवितः एवं भिन्नमतिस्ताभ्यां सत्राजितम् असत्तमः शयानमवधि लोभात् स पापः क्षीणजीवितः विक्रोशमानानां क्रन्दन्तीनाम् अनाथवत् पशून् सौनिकवत् मणिमादाय जग्विवान् स्त्रीणां विक्रोशमानानां क्रन्दन्तीनाम् अनाथवत् हत्वा पशून् सौनिकवत्
पितरं हतं वीक्ष्य सुचार्पिता यभामातपितरं हतं वीक्ष्य सुचार्पिता सत्यभामातपितरं हतं वीक्ष्य सुचार्पिता भक्ता तथा तेति हा हतास्मीति मुह्यति हतास्मीति मुह्यति हतास्मीति मुह्यति सत्यभामातपितरं हतं वीक्ष्य सुचार्पिता हतास्मीति मुह्यति द्रोण्यामृतं प्रास्य जगाम गजसाह्वयम् तेलद्रोण्यामृतं प्रास्य जगाम गजसाह्वयम् तेलद्रोण्यामृतं प्रास्य जगाम गजसाह्वयम् कृष्णाय विदितार्थाय तप्ता चक्यौ पितुर्वधम् कृष्णाय विदितार्थाय तप्ता चक्यौ पितुर्वधम् कृष्णाय विदितार्थाय तप्ता चक्यौ पितुर्वधम् तैलद्रोण्यामृतं प्रास्य जगाम गजसाह्वयम् कृष्णाय विदितार्थाय तप्ता चक्यौ पितुर्वधम् कन्येश्वरो राजन् अनुसृत्य निलोकता कन्येश्वरो राजन्ननुसृत्य नृलोकता तदा कन्येश्वरो राजन्ननुसृत्य नृलोकता महो नः परमं कष्टं नित्यस्राक्षौ विलेपतुः आनः परमं कष्टं नित्यस्राक्षौ विलेपतुः आनः परमं कष्टं नित्यस्राक्षौ विलेपतुः तदा कन्येश्वरो राजन्ननुसृत्य नृलोकता आनः परमं कष्टं नित्यस्राक्षौ विलेपतुः आरभ्य भगवान् तस्मात् स भार्यस्याग्रजः पुरम् आरभ्य भगवान् तस्मात् स भार्यस्याग्रजः पुरम् आरभ्य भगवान् तस्मात् स भार्यस्याग्रजः पुरम् धन्वानमारेभे अन्तुं मर्तुं मणिं ततः धन्वानमारेभे हन्तुं हर्तुं मणिं ततः सदधन्वानमारेभे हर्तुं मणिं ततः आगत्य भगवान् तस्मात् स भार्यस्याग्रजः पुरम् सदधन्वानमारेभे हर्तुं मणिं ततः सोऽपि कृष्णोद्यमं ज्ञात्वा भीतः प्राणपरीप्सया कृष्णोद्यमं ज्ञात्वा भीतः प्राणपरीप्सया सोऽपि कृष्णोद्यमं ज्ञात्वा भीतः प्राणपरीप्सया महाये कृतवर्माणम् अयाचत स चाब्रवीत् आहाये कृतवर्माणम् अयाचत स चाब्रवीत् साहाय्ये कृतवर्माणम् अयाचत स चाब्रवीत् सोऽपि कृष्णोद्यमं ज्ञात्वा भीतः प्राणपरीप्सया साहाय्ये कृतवर्माणम् अयाचत स चाब्रवीत् अहम् ईश्वरयो कुर्यां हेलनं रामकृष्णयोः अहम् ईश्वरयोः कुर्यां हेलनं रामकृष्णयोः नाहम् ईश्वरयोः कुर्यां हेलनं रामकृष्णयोः क्षेमाय कल्पेत तयोः वृजिनमाचरन् क्षेमाय कल्पेत तयोः वृजिनमाचरन् क्षेमाय कल्पेत तयोः वृजिनमाचरन् नाहमीश्वरयोः कुर्यां हेलनं रामकृष्णयोः क्षेमाय कल्पेत तयोः वृजिनमाचरन् सहानुगोपीतो यद्वेषात्याजितश्रिया सहानुभूतो यद्वेषाध्यादितश्रिया सहानुभूतो यद्वेषाध्यादितश्रिया जरासन्धः सप्तदश संयुगान् विरथो गतः जरासन्धः सप्तदश संयुगान् विरथो गतः जरासन्धः सप्तदश संयुगान् विरथो गतः कंसः सहानुभूतो यद्वेषाध्यादितश्रिया जरासन्धः सप्तदश संयुगान्
प्रत्याख्यातस्य च अक्रूरं प्राश्निग्राहं मयाचत प्रत्याख्यातस्य चाक्रूरं वार्ष्णिग्राहमयाचत प्रत्याख्यातस्य चाक्रूरं वार्ष्णिग्राहमयाचत सतो विरुध्येत विद्वानीश्वरयोर्बलम् सोऽप्याहतो विरुध्येत विद्वानीश्वरयोर्बलम् सोऽप्याहतो विरुध्येत विद्वानीश्वरयोर्बलम् प्रत्याख्यातस्य चाक्रूरं वार्ष्णिग्राहमयाचत सोऽप्याहतो विरुध्येत विद्वानीश्वरयोर्बलम् लीलया विश्वं सृजत्यवति हन्ति चीत् अन्ति च एलं लीलया विश्वं सृजत्यवति हन्ति च एलं लीलया विश्वं सृजत्यवति हन्ति च विश्वसृजो यस्य न विदुः मोहिता जया येषां विश्वसृजो यस्य न विदुः मोहिता जया येषां विश्वसृजो यस्य न विदुः मोहिता जया यैदं लीलया विश्वं सृजत्यवति हन्ति च येषां विश्वसृजो यस्य न विदुः मोहिता जया सप्तहायन शैलम् उत्पाटीकेन पाणिना सप्तहायनशैलम् उत्पाटीकेन पाणिना सप्तहायनशैलम् उत्पाटीकेन पाणिना लीलया बाल उच्चिलीन्द्रमिवार्भकः लीलया बालमुच्छिलीन्द्रमिवार्भकः लीलया बालमुच्छिलीन्द्रमिवार्भकः यः सप्तहायनशैलम् उत्पाटीकेन पाणिना लीलया बालमुच्छिलीन्द्रमिवार्भकः नमस्तस्मै भगवते कृष्णाय अद्भुतकर्मणे नमस्तस्मै भगवते कृष्णाय अद्भुतकर्मणे नमस्तस्मै भगवते कृष्णाय अद्भुतकर्मणे अनन्ताय आदिभूताय कूटस्थायात्मने नमः अनन्ताय आदिभूताय कूटस्थायात्मने नमः अनन्ताय आदिभूताय कूटस्थायात्मने नमः नमस्तस्मै भगवते कृष्णाय अद्भुतकर्मणे अनन्ताय आदिभूताय कूटस्थायात्मने नमः प्रत्याख्यातस्य तेनापि शतधन्वा महामणिम् प्रत्याख्यातस्य तेनापि शतधन्वा महामणिम् प्रत्याख्यातस्य तेनापि शतधन्वा महामणिम् यस्य अश्वमारुह्य शतयोजनगम्ययौ तस्मिन् यस्य अश्वमारुह्य शतयोजनगम्ययौ तस्मिन् यस्य अश्वमारुह्य शतयोजनगम्ययौ प्रत्याख्यातस्य तेनापि शतधन्वा महामणिम् तस्मिन् यस्य अश्वमारुह्य शतयोजनगम्ययौ गरुडध्वजमारुह्य रथं रामजनार्दनौ गरुडध्वजमारुह्य रथं रामजनार्दनौ गरुडध्वजमारुह्य रथं रामजनार्दनौ यात महावेगैरश्वैराजन् गुरुद्रुहम् अन्वयातां महावेगैरश्वैराजन् गुरुद्रुहम् अन्वयातां महावेगैरश्वैराजन् गुरुद्रुहम् गरुडध्वजमारुह्य रथं रामजनार्दनौ अन्वयातां महावेगैरश्वैराजन् गुरुद्रुहम् लीलायामुपवने विसृज्य पतितं हयम् मिथिलायामुपवने विसृज्य पतितं हयम् मिथिलायामुपवने विसृज्य पतितं हयम् पद्भ्यामदावत् सन्त्रस्तः कृष्णोऽपि अन्वद्रवदृशा पद्भ्यामदावत् सन्त्रस्तः कृष्णोऽपि अन्वद्रवदृशा पद्भ्यामदावत् सन्त्रस्तः कृष्णोऽपि अन्वद्रवदृशा मिथिलायामुपवने विसृज्य पतितं हयम् पद्भ्यामदावत् सन्त्रस्तः कृष्णोऽपि
देहे भगवान् तस्य पदातिः तिग्मनेमिना चक्रेण शिर उत्कृत्य वाससो व्यचिनोन्मणिम् नमः।